अभिवादये अहमस्मि गवीश द्विवेदी। यत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य पश्चिमबङ्गालराज्यस्य यात्रां कुर्यात्। प्रायः 32,000,00,000-रूप्यकात्मकयोः राष्ट्रियराजमार्गपरियोजनयोः असौ शुभारम्भं कुर्यात्। प्रतिवेशी देशैः सह पश्चिमबङ्गालसम्पर्कक्रमे भवेत् अनेन परिष्कृतिः। पश्चिमबङ्गालयात्रायाः अनन्तरम् असमराज्यं गमिष्यति प्रधानमन्त्री नरेन्द्र मोदी। गुवाहाटी नगरस्थिते विमानपत्तने बैम्बू आर्किड्स् इत्याख्यस्य स्थात्रभवनस्य असौ कुर्यात् उद्घाटनं। नामरूप फर्टिलाइजर प्लांट इत्येतस्य अपि आधारशिलां स्थापयेत् असौ। सीरिया देशे स्वसैनिकेषु जातेन आक्रमणेन सन्त्रस्तः संयुक्तराज्यामेरिकादेशः ISIS इत्यस्य 70 स्थानेषु कृतं हॉक आई स्ट्राइक इत्याख्यं प्रतीकाराभियानम्। आक्रमणेन हानिः अधिका इति सूचना अस्ति अप्यमाना। नेशनल हेराल्ड इत्येतस्मिन् वादश्रवणक्रमे सोनिया गांधी राहुल गांधी इत्येतौ विरुध्य दिल्लीस्थम् उच्चन्यायालयं प्राप्नोत् प्रवर्तननिदेशालयः। प्रविष्टे प्रतिवेदने संज्ञानं न कर्तुं यः निर्णयः स्वीकृतः तस्य न्यायालयीयादेशस्य विरोधे कृतमेतत् समाह्वानम्। अहमदाबादनगरे हार्दिकस्य तेलकस्य च भद्रप्रदर्शनस्य अनन्तरं कन्दुकक्षेपकैः अपि कृतम् उत्कृष्टं प्रदर्शनं। दक्षिणाफ्रीकादलं विरुध्य पञ्चस्पर्धान्वितायां T20 शृङ्खलायां तावत् 3-1 इत्याङ्कान्तरालेन भारतस्य प्रभुत्वम्। प्रधानमन्त्री नरेन्द्र मोदी पश्चिमबङ्गालराज्यस्य असमराज्यस्य च द्विदिवसीयप्रवासम् अद्य कुर्यात्। प्रवासावधौ तावत् प्रधानमन्त्री पश्चिमबङ्गालराज्ये द्वयोः राष्ट्रियराजमार्गपरियोजनयोः शुभारम्भं शिलान्यासं च कुर्यात्। ततः च प्रधानमन्त्री असमराज्यस्य गुवाहाटीनगरं प्राप्नुयात्। तत्र च असौ गोपीनाथ बारदोलोई अन्ताराष्ट्रियविमानपत्तनस्य नवनिर्मितस्य स्थात्रभवनस्य अपि शुभारम्भं कुर्यात्। प्रधानमन्त्री नरेन्द्र मोदी पारम्परिकचिकित्सापरे वैश्विकशिखरसम्मेलने भारतमण्डपम् इत्यत्र सहभागितां कृतवान्। पारम्परिकचिकित्साक्षेत्रे आयोजितम् एतत् हि सम्मेलनं विश्वस्वास्थ्यसङ्घटनस्य द्वितीयं वैश्विकसम्मेलनम् आसीत्। प्रधानमन्त्री तत्र प्रदर्शनीम् अपि अवलोकितवान्। नूतने युगे पारम्परिकचिकित्साक्षेत्रं संवर्धयितुं प्रधानमन्त्री नरेन्द्र मोदी प्रविधेः विज्ञानस्य अनुसन्धानस्य च प्रयोगम् अधिकं कर्तुम् आग्रहं कृतवान्। विश्वस्वास्थ्यसङ्घटनेन पारम्परिकचिकित्साक्षेत्रे आयोजिते द्वितीये वैश्विकसम्मेलने प्रधानमन्त्री आयुषक्षेत्राय माई आयुष इंटीग्रेटेड सर्विसेज पोर्टल इत्याख्यस्य आङ्किकीयपटलस्य शुभारम्भमपि कृतवान्। असौ उक्तवान् यत् पारम्परिकचिकित्सा वर्तमानकालिकी एव न अपितु भविष्यवर्ती समाह्वानानि अपि अंकितानि कुर्यात्। सहैव सन्तोषम् असौ उक्तवान् G20 इत्यस्य अध्यक्षताक्रमे प्रथमवैश्विकसम्मेलनावधौ ये सङ्कल्पाः स्वीकृताः आसन् ते परिणतिम् आप्तवन्तः इति। इस समिट के आउटकम को स्थायी रूप देने के लिए एक महत्वपूर्ण कदम उठाए गए हैं। ट्रेडिशनल मेडिसिन ग्लोबल लाइब्रेरी के रूप में एक ऐसा ग्लोबल प्लेटफॉर्म शुरू किया गया है जो ट्रेडिशनल मेडिसिन से जुड़े वैज्ञानिक डेटा और पॉलिसी डॉक्यूमेंट्स को एक जगह सुरक्षित करेगा। इससे उपयोगी जानकारी हर देश तक समान रूप से पहुंचने का रास्ता आसान होगा। इस लाइब्रेरी की घोषणा भारत की G20 प्रेसिडेंसी के दौरान पहली WHO ग्लोबल समिट में की गई थी। आज ये संकल्प साकार हो गया है। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या तेलङ्गानाराज्यस्य हैदराबादनगरे समायोजितं राज्यलोकसेवायोगानाम् अध्यक्षाणां राष्ट्रियं सम्मेलनम्
उद्घाटितवती। द्विदिवसीये एतस्मिन् सम्मेलने देशस्य राज्यवर्तिनां लोकसेवायोगानाम् अध्यक्षाः अथ वरिष्ठाधिकारिणः सम्मिलिताः अभवन्। एतस्मिन् अवसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या कथितवती यत् लोकसेवायोगैः परीक्षासु सम्मिलितानाम् अभ्यर्थिनां चयनप्रक्रियाक्रमे सत्यनिष्ठा शुचिता च परिपालनीया इति। Indian emergence as an important economic and political power has been made possible by the major contribution of the civil servants selected and groomed by the public service commissions in the country. You have been contributing to India's story of growth and development through the commissions you lead. तावत् एतस्मिन् सम्मेलने प्राशासकीय वृत्त्यवसर प्रदान प्रक्रियायां समागताभिः समस्याभिः सह विविधेषु परिष्कारादिषु विषयेषु गहनतया चर्चा जाता। तत्रैव राष्ट्रपतिवर्या अभिव्यक्तवती यत् भारतं वर्तमानसमये विश्वस्य तीव्रगत्या वर्धमानम् अर्थव्यवस्थारूपमस्ति। एतदर्थं 47-अधिक-2000 यावत् विकसितभारतपरं लक्ष्यम् अवाप्तुं कुशलप्राशासनिकव्यवस्था अत्यावश्यकी अस्ति इति। India is the world's fastest growing major economy and also a nation marked by enormous diversity, needs most effective governance system at all levels. The country is aiming to be the third largest economy in the world in the near future. We are also moving towards achieving the goal of Viksit Bharat by 2047. I am sure that the Public Service Commissions will continue to fulfill their responsibilities and contribute towards building a future-ready team of civil servants selected and guided by them. लोकसभायाः शीतकालिकं सत्रं ह्यः पूर्णतां गतं। सदनस्य तावत् कार्याचरणम् अनिश्चितकालं यावत् मध्ये एव स्थगितं जातम्। अवधातव्यमस्ति यत् एतस्मिन् अवधौ आहत्य 15 संख्याकानि उपवेशनानि समभवन्। अत्रावसरे लोकसभाध्यक्षः ओम बिड़ला इत्येषः संसूचितवान् यत् एतस्मिन् शीतकालिके सत्रे लोकसभायाः समग्रोत्पादकता प्रतिशतं 11% यावत् आसीत् इति। इस सत्र में हमने 15 बैठकें की। आप सभी के सहयोग से इस सत्र में सभा की उत्पादकता 111% रही। सभी माननीय सदस्यों ने देर रात्रि तक बैठकर सदन चलाने में सहयोग किया, इसके लिए मैं आपका धन्यवाद देता हूं। तत्रैव शीतकालिकस्य सत्रस्य समापनस्य अनन्तरं लोकसभाध्यक्षः ओम बिड़ला इत्येषः संसद्भवनस्थिते स्वीये कक्षे राजनीतिकदलानां वरिष्ठैः नेतृभिः अथ सांसदैः साकं मेलनमपि विहितवान्। अत्र अवधौ प्रधानमन्त्री नरेन्द्रमोदी, रक्षामन्त्री राजनाथसिंहः, केन्द्रीयमन्त्री अर्जुनराम मेघवालः, कांग्रेस दलस्य सांसदः प्रियंका गान्धिः, सपादलीयः सांसदः धर्मेन्द्र यादवः, अन्ये च वरिष्ठाः नेतारः समुपस्थिताः आसन्। तत्रैव राज्यसभायाम् एतस्मिन् शीतकालिके सत्रे कार्योत्पादकता प्रतिशतं 21% यावत् आसीत्। एतन्मध्ये राज्यसभायाः सभापतिः सीपी राधाकृष्णन्वर्यः संसूचितवान् यत् एतस्मिन् सत्रे महत्त्वपूर्णानि विधिगतानि कार्याचरणानि सुसम्पन्नानि। शीतकालिके एतस्मिन् सदनगते सत्रे वन्दे मातरं सदृशेषु महत्त्वपूर्णविषयेषु अपि चर्चाः तत्र समभवन्। उच्चसदनस्य सभापतिरूपेण तावत् राधाकृष्णन्वर्यस्य इदं प्रथमं सत्रम् अवर्तत। तावत् सदनस्य कार्याचरणं सुचारुतया सञ्चालनार्थं सभापतिवर्यः उपसभापतिं, सदनस्य सदस्यकर्मचारिणः च प्रति आभारभावं प्रकटितवान्। अवधातव्यमस्ति यत् वन्दे मातरं राष्ट्रगीतस्य अनन्तरं सभापतिः राज्यसभायाः सत्रम् अनिश्चितकालं यावत् स्थगितवान् इति। प्रवर्तन निदेशालयः गतदिने नेशनल हेराल्ड इत्याख्ये प्रकरणे सोनिया गान्धिं, राहुल गान्धिं समेत्य अन्यान् विरुध्य दिल्ली स्थिते उच्चन्यायालये याचिकां प्रस्तुतवान्। तावत् एतस्यां हि ख्यापितयाचिकायां सम्भाव्यमानं वादश्रवणम् आगामि सप्ताहे भवितुम् अर्हति। प्रवर्तन निदेशालयः डिसेम्बर मासस्य 16 दिनाङ्के न्यायालयस्य तम् आदेशं निराकृतवान्, यस्मिन् उल्लिखितमासीत् यत् एतस्मिन् प्रकरणे सम्बद्धाभिकरणस्य संज्ञानस्वीकरणं विधिगतरूपेण अस्वीकार्यमस्ति, यतः प्रकरणमिदं प्राथमिक्याम् आधृतं नैव इति।
विदेशमन्त्री डॉक्टर एस जयशङ्करः नवदिल्ल्यां नीदरल्याण्ड्स् देशस्य विदेशमन्त्रिणं डेविड वेन् वील् इत्येतं मिलितवान्। मेलनक्रमे उभयोः नेत्रोः मिथः द्विपक्षीयसहयोगं समाश्रित्य व्यापकचर्चा अथ धनात्मिकी चर्चा च सञ्जाता। वार्तावधौ व्यापार, रक्षा, जलपोत परिवहन, जलप्रबन्धन, कृषि, स्वास्थ्य, संस्कृति सदृशेभ्यः प्रमुखेभ्यः क्षेत्रेभ्यः पारस्परिकी सहमतिः जाता। तावत् उपवेशनावधौ नवीकरणीयोर्जादि सदृशेषु उदीयमानेषु क्षेत्रेषु विचारविमर्शः अभवत्। एतेन सहैव उभौ देशौ बहुपक्षीयसहयोगक्रमे वैश्विकप्रसङ्गेषु च स्वं स्वं पक्षम् उपस्थापितवन्तौ। एतेन सहैव विदेशमन्त्री एस जयशङ्करः स्वकं वक्तव्यमपि प्रकाशितवान्। असौ तत्र कथितवान् यत् भारत यूरोपीय संघस्य सम्बन्धान् इतोपि दृढान् कर्तुं नीदरल्याण्ड्स् देशः विहितं समर्थनं प्रशंसितवान् इति। केन्द्रीय संस्कृत विश्वविद्यालयस्य आर्थिक सहयोगेन गुजरात राज्यस्य वेरावलस्थिते श्री सोमनाथ संस्कृत विश्वविद्यालये त्रिदिवसीयायाः वैदिकगणितकार्यशालायाः आयोजनं जायमानमस्ति। अस्याः कार्यशालायाः उद्घाटनसमारोहः डिसेम्बर् मासस्य 18 दिनाङ्के विश्वविद्यालयपरिसरे सम्पन्नः। उद्घाटनसमारोहे अध्यक्षरूपेण श्री सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिः सुकान्तकुमारसेनापतिवर्यः, मुख्यातिथिरूपेण वरतन्तु संस्कृत महाविद्यालयस्य प्राचार्यः डॉक्टर नरेन्द्र पंचोली महोदयः च उपस्थितौ आस्ताम्। सहैव विश्वविद्यालयस्य कुलसचिवः डॉक्टर महेश कुमार मेतरा महोदयः, अनुस्नातक विभागस्य निदेशकः प्रोफेसर विनोद कुमार झाः, अन्ये च वरिष्ठाधिकारिणः तत्र उपस्थिताः आसन्। प्रायः 50 अभ्यर्थिनः एतस्यां कार्यशालायां सहभागितां कुर्वन्तः सन्ति। भारतीय ज्ञानपरम्परा संवर्धनपरे एतस्मिन् कार्यक्रमे प्रोफेसर सुकान्तकुमार सेनापतिवर्यः उक्तवान्, वैदिकगणितस्य मूलं वेदेषु वर्तते, वेदेभ्यः एव गणितशास्त्रस्य उत्पत्तिः अभवत् इति। अहमदाबादनगरे हार्दिकस्य तिलकस्य च भद्रप्रदर्शनस्य अनन्तरं कन्दुकक्षेपकैः अपि उत्कृष्टं प्रदर्शनं तत्र कृतं। दक्षिणाफ्रीकादलं विरुध्य 5 स्पर्धान्वितायां T20 शृङ्खलायां तावत् 3-1 इत्यङ्कान्तरालेन भारतस्य प्रभुत्वं तत्र स्थापितं गतम् इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।